आगे जाओ जगन्नाथ। हरि बोलो हरि बोलो हरि हरि बोलो हरि हरि बोलो हरि बोलो हरि हरि बोलो वंदे हन्मंगलात्मानं भासदवाग्मेद विग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं कृष्णं हरिहरं प्रभो जितेन्द्रियं जितत्माभि पञ्चदेवताः गुरुं च रामचन्द्रं च वासुदेवाविधानकं वेदः शिवशिवो वेदो वेदं च ॐ हरे ॐ नो भद्राः क्रतवो यन्तो विश्वातो तवधासो अपरेताः देवानां सख्यमपासे देवा वयं देवानो आयोन्यसो मसु हरि बोलो हरि हरि बोलो शृण्वन्तं धन्यायो वम् तमेशानं जगतस्तोषपातं ध्येयं जन्ममावासे होमहे स्वयं मोहानो स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमे स्वस्ति नो बृहस्पतिर्दधातु वृषार्वा मारुतः पृथ्वीमातरः शुभं यावानो वेदाते सोयगवायाः अग्नेयो हामनयसो विश्वेनो देवा अवसागमन्येहासो यत्र पितरो भवन्ति मानो अत्कारेरे शतायर्गन्तोः आदिदेवस्मतयः सान्त्रविश्वे देवाः सान्त्रप्रभक्को शान्तिः शान्तिरेव शान्तिः सामा शान्तिरे देहरिः